जलाशयगुम्भसंहृतवचः सन्दर्भगर्भोल्लसत् टीकाभावविबोधनाय जगतां यस्यावतारो जनी तत्तादृक्षदुरन्तसन्तततपः सन्तानसन्तोषित श्रीकान्तं सुगुणं रघुत्तमगुरुं वन्दे परं देशिकम् सच्छास्त्रामलभावबोधकिरणैः संवर्धयन्मध्वसत् सिद्धान्ताब्धिमनन्तशिष्यकुमुदव्रातं विकासं नयन् उद्भूतो रघुवर्यतीर्थजलधेस्तापत्रयं त्रासयन् यस्तं नौमि रघुत्तमाख्यशशिनं श्रीविष्णुपादाश्रयम् उद्यन्मार्तण्डसङ्काशं दण्डमालाकमण्डलून् धरं कौपीनसूत्रं च सीताराघवमानसम् श्रीनिवासेन वन्द्याङ्घ्रिं तुलसीदामभूषणम् ध्यायेद्रघूत्तमगुरुं सर्वसौख्यप्रदं नृणाम् रघूत्तमगुरुं नौमि शान्त्यादिगुणमण्डितम् रघूत्तमपदद्वन्द्वकञ्जभृङ्गायितान्तरम् रघूत्तमगुरुं वन्दे रघूत्तमपदार्चकम् गाम्भीर्येणार्थबाहुल्यटीकातात्पर्यबोधकम् भावबोधकृतं नौमि भावभावितभावुकम् भावभाजं भावजादिपरीभावपरायणम् सन्न्यायविवृतेष्टीकाशेषसम्पूर्णकारिणम् टीकां दृष्ट्वा पेटिकानां निचयं च चकारयः प्रमेयमणिमालानां स्थापनाय महामतिः।